घंटाशूलहलानि शंखमुसले चक्रं धनुसायकं हस्ताब्जैर्दधतिं धनान्तविलसत् चेतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतां आधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुंभादिदैत्यार्दिनिम् शुंभनिशुंभाभ्याम् असुराभ्याम् शचीपते त्रैलोक्यम् यज्ञभागाश्च हृता मदबलाश्रयात् तावेव सूर्यताम् तद्वत् अधिकारम् तथैन्दवम् कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतूर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्ञः पराजिता हृताधिकारा स्त्रीदशा स्ताभ्याम् सर्वे निराकृताः महासुराभ्याम् ताम् देवी संस्मरन्त्यपराजिताम् तयास्माकम् वरो दत्तो यथा पत्सु स्मृताखिलाः भवताम् नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिम् देवा हीमवन्तम् नगेश्वरम् जगमुस्तत्र ततो देवीम् विष्णुमायाम् प्रतुष्टुः देवाऊचु नमो देवै महादेव्यै शिवायै सततं नमः नमः प्रकृतै भद्रायै नियतः प्रणतः स्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्रै नमो नमः ज्योत्स्नायै चेन्दुरूपेण्यै सुखायै सततं नमः कल्याण्यै प्रणतां बुद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसंयातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्य
मात्रायै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः।
या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृत्नत् एतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरै पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सानः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धतदैत्यतापितै अस्माभिरीशा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिर्वाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमव्याययौतो ये जाह्नव्यानृपनन्दन। सा ब्रवित्तां सुरान् सुभ्रू भवद्भिः स्तूयतेऽत्र का शरीरकोशतश्चास्य समुद्भूता ब्रवीच्छिवा। स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतै देवैः समेतै समरे निशुम्भेन पराजितै। शरीरकोशाद्यत्तस्या पार्वत्या निःसृताम्बिका कौशकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ददर्श चण्डुमुण्डश्च मृत्यौ शुम्भनिशुम्भयो। ताभ्यां शुम्भाय चाख्याता
अतीव सुमनोहरा काव्यास्ते स्त्री महाराज भासयन्ति हिमाचलम् नैव ताद्र क्वचिद्रूपम् द्रष्ट्वम् केनचिदुत्तमम् ज्ञायताम् काव्यसौ देवी गृह्यताम् चासुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र ताम् भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतम् भान्ति ते गृहे ऐरावत समानितो गजरत्नम् पुरन्दरा पारिजाततरुश्चायम् तथैवोच्चैश्रवाहय विमानम् हंससंयुक्तम् एतत्तिष्ठति तैङ्गणे रत्नभूतमिहानीतम् यदा सिद्वेदसोद्भुतम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीम् ददौ चाभिर्मालामम्लानपङ्कजाम् छत्रम् ते वारुणम् गेहे काञ्चनः सा वितिष्ठति तथायम् स्यन्दनवरो यः पुरासित् प्रजापते मृत्योरुत्क्रान्तिदा नाम शक्तिरीश त्वया हृता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यम् अग्निशौचै च वाससी एवम् दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषीरुवाच निशम्येतीव च शुम्भ सदता चण्डमुण्डयो प्रेषयामास सुग्रीवम् दूतम् देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु स तत्र गत्वा यत्रास्ते शैलोते शेति शोभने सा देवी ताम् ततः प्राह श्लक्षणम् मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भ त्रैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताग्नः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारी स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहम् सर्वा
नुपाश्रामि पृथक् पृथक्। त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनम्। क्षीरोदमथनोद्भूत मश्वरत्नं ममामरेः उच्चैश्रवससंज्ञं तत् प्रणिपत्य समर्पितम्। यानि चान्यानि देवेषु गंधर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने। स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम्। सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम्। मां वा ममानुजं वापि निशुम्भमुरुविक्रमम्। भजत्वं चञ्चलापाङ्गी रत्नभूतांसि वै यतः। परमैश्वर्यमतुलम् प्राप्स्यसे मत्परिग्रहात्। एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। ऋषिरुवाच। इत्युक्ता सा तदा देवी गंभीरान्तः स्मिता जगौ। दुर्गा भगवती भद्रा ययेदं धार्यते जगत्। देव्युवाच। सत्यमुक्तं त्वया नात्रं मिथ्या किञ्चित् वयोदितम्। त्रैलोक्याधिपतिः शुंभो निशुम्भश्चापितादृशः। किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथम्। श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कुता पुरा। यो मा जयति संग्रामे यो मे दर्पं व्यपोहति। यो मे प्रतिबलो लोके स मे भर्ता भविष्यति। तदा गच्छतु शुंभोत्र निशुंभो वा महासुरः। मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु। दूतोवाच। अवलिप्तासि मैवं त्वं देवी ब्रूहिं ममाग्रतः। त्रैलोक्ये कः पुमांस्तिष्ठ अग्रे शुम्भनिशुम्भयोः। अन्येषामपि दैत्यानां सर्वे देवान् वै युधि। तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका। इन्द्राद्यः सकला देवा स्तस्थुर्येषां न संयुगे। शुम्भादीनां कथं तेषां